सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। दुर्लभं त्रयमेवैतद् देवानुग्ररहेतुकं मनुष्यत्वं मुमुक्षुत्वं महापुरुषसंश्रयः। लब्ध्वा कथञ्चिन्नरजन्म दुर्लभं तत्रापि पुंस्त्वं श्रुतिपारदर्शनम् यस्वात्ममुक्त्यै नयते तमूढधीः सह्यात्महा स्वं विनिहन्त्य सद्ग्रहात्। पठन्तु शास्त्राणि यजन्तु देवान् कुर्वन्तु कर्माणि भजन्तु देवताः। आत्मैक्यबोधेन विना विमुक्तिः न सिद्ध्यति ब्रह्मशतान्तरेऽपि। चित्तस्य शुद्धये कर्म न तु वस्तूपलब्धये। वस्तुसिद्धिर्विचारेण न किञ्चित् कर्म कोटिभिः। अतो विचारः कर्तव्यः जिज्ञासोरात्मवस्तुनः। समासाद्य दया सिन्धुं गुरुं ब्रह्मविदुत्तमम्। अधिकारिणमाशास्ते फलसिद्धिर्विशेषतः। उपायादेशकालाद्याः सन्त्यस्मिन् सहकारिणः। साधनान्यत्र चत्वारि कथितानि मनीषिभिः। एषु सत्स्वेव सन्निष्ठा यदभावेन सिद्ध्यति। आदौ नित्यानित्यवस्तुविवेकः परिगण्यते। इहामुत्र फलभोगविरागस्तदनन्तरं शमादिषट्कसम्पत्तिः मुमुक्षुत्वमिति स्फुटम्। ब्रह्मसत्यं जगन्मिथ्या इत्येवं रूपो विनिश्चयः। सोऽयं नित्यानित्यवस्तुविवेकः समुदाहृतः। तद्वैराग्यं जिहासाया दर्शनश्रवणादिभिः। देहादिब्रह्मपर्यन्ते ह्यनित्ये भोगवस्तुनि। विरज्य विषयव्रातात् दोषदृष्ट्या मुहुर्मुहुः। स्वलक्ष्ये नियतावस्था मनसः शम उच्यते। विषयेभ्यः परावर्त्य स्थापनं स्वस्वगोलके। उभयेषामिन्द्रियाणां सदमः परिकीर्तितः। बाह्यानालम्बनं वृत्तेः एषोपरतिरुत्तमा। सहनं सर्वदुःखानाम् अप्रतीकारपूर्वकं। चिन्ताविलापरहितं सा तितिक्षा निगद्यते। शास्त्रस्य गुरुवाक्यस्य सत्यबुद्ध्यावधारणा सा श्रद्धा कथिता सद्भिः यया वस्तूपलभ्यते। सर्वदा स्थापनं बुद्धेः शुद्धे ब्रह्मणि सर्वदा। तत्समाधानमित्युक्तं न तु चित्तस्य लालनम्। अहङ्कारादिदेहान्तान् बन्धानज्ञानकल्पितान् स्वस्वरूपावबोधेन मोक्तुमिच्छा मुमुक्षुता। उक्तसाधनसम्पन्नः तत्त्वजिज्ञासुरात्मनः। उपसीदेद्गुरुं प्राज्ञं यस्माद्बन्धविमोक्षणम्। श्रोत्रियो वृजिनो कामहतो यो ब्रह्मवित्तमः। ब्रह्मण्युपरतः शान्तः निरिन्धन इवानलः। अहेतुकदया सिन्धुः बन्धुरानमतां सताम्। तमाराध्य गुरुं भक्त्या प्रक्वप्रक्षयसेवनैः। प्रसन्नं तमनुप्राप्य पृच्छे ज्ञातव्यमात्मनः। दुर्वारसंसारदवाग्नितप्तं दोधूयमानं दुरदृष्टवातैः। भीतं प्रपन्नं परिपाहि मृत्योः शरण्यमन्यं यदहं न जाने। शान्ता महान्तो निवसन्ति सन्तः वसन्तवल्लोकहितं चरन्तः। तीर्णा स्वयं भीमभवार्णवं जनान् अहेतुनान्यानपि तारयन्तः। मा भैष्टविद्वंस्तव नास्त्यपायः संसारसिन्धोस्तरणेऽस्त्युपायः। एनैव यातायतयोऽस्य पारं तमेव मार्गं तव निर्दिशामि। अज्ञानयोगात् परमात्मनस्तव ह्यनात्मबन्धस्तत एव संसृतिः। तयोर्विवेकोदितबोधवह्निः अज्ञानकार्यं प्रदहेत् समूलम्। को नाम बन्धः कथमेष आगतः कथं प्रतिष्ठास्य कथं विमोक्षः। कोऽसावनात्मा परमः क आत्मा तयोर्विवेकः कथमेतदुच्यताम्। यद्बोधव्यं तवेदानीम् आत्मानात्मविवेचनम् तदुच्यते मया सम्यक् श्रुत्वात्मन्यवधारय। पञ्चीकृतेभ्यो भूतेभ्यः स्थूलेभ्यः पूर्वकर्मणा समुत्पन्नमिदं स्थूलं भोगायतनमात्मनः। अवस्था जागरस्तस्य स्थूलार्थानुभवो यतः। वागादिपञ्चश्रवणादिपञ्च प्राणादिपञ्चाभ्रमुखानि पञ्च बुद्ध्याद्यविद्यापि च कामकर्मणि पुर्यष्टकं सूक्ष्मशरीरमाहुः। इदं शरीरं शृणु सूक्ष्मसंज्ञितं लिङ्गं त्वपञ्चीकृतभूतसम्भवम्। सवासनं कर्मफलानुभावकं स्वाज्ञानतो नादिरुपाधिरात्मनः। स्वप्नो भवत्यस्य विभक्त्यवस्था स्वमात्रशेषेण विभाति यत्र। सर्वव्यापृतिकरणं लिङ्गम् इदं स्याच्चिदात्मनः पुंसः। वास्यादिकमिव तक्ष्णः तेनैवात्मा भवत्यसङ्गोऽयम्। अव्यक्तनाम्नि परमेश शक्तिः अनाद्यविद्या त्रिगुणात्मिका परा कार्यानुमेया सुधियैव माया। यया जगत्सर्वमिदं प्रसूयते। सन्नाप्यसन्नाप्युभयात्मिका नो भिन्नाप्यभिन्नाप्युभयात्मिका नो साङ्गाप्यनङ्गा ह्युभयात्मिका नो महाद्भुता निर्वचनीयरूपा। अव्यक्तमेतत्त्रिगुणैर्निरुक्तं तत्कारणं नाम शरीरमात्मनः। सुषुप्तिरेतस्य विभक्त्यवस्था प्रलीनसर्वेन्द्रियबुद्धिवृत्तिः। अथ ते सम्प्रवक्ष्यामि स्वरूपं परमात्मनः यद्विज्ञाय नरो बन्धात् मुक्तः कैवल्यमश्नुते। अस्ति कश्चित् स्वयं नित्यम् अहं प्रत्ययलम्बनः अवस्थात्रयसाक्षी सन् पञ्चकोशविलक्षणः। यो विजानाति सकलं जाग्रत्स्वप्नसुषुप्तिषु बुद्धितद्वृत्तिसद्भावम् अभावमहमित्ययम्। यः पश्यति स्वयं सर्वं यं न पश्यति कश्चन यश्चेतयति बुद्ध्यादि न तद्यं चेतयत्ययम्। प्रकृतिविकृतिभिन्नः शुद्धबोधस्वभावः सदसदिदमशेषं भासयन्निर्विशेषः। विलसति परमात्मा जाग्रदादिष्वस्थासु अहमहमिति साक्षात् साक्षिरूपेण बुद्धेः। अत्रानात्मन्यहमिति मतिः बन्ध एषोऽस्य पुंसः प्राप्तो ज्ञानाज्जननमरणक्लेशसम्पातहेतुः। येनैवायं वपुरिदमसत् सत्यमित्यात्मबुद्ध्या पुष्यत्युक्ष्यत्यवति विषयैः तन्तुभिः कोशकृद्वत्। अखण्डनित्याद्वयबोधशक्त्या स्फुरन्तमात्मानमनन्तवैभवम् समावृणोत्यावृतिशक्तिरेषा तमोमयी राहुरिवार्कबिम्बम्। तिरोभूते स्वात्मनि अमलतरतेजोवति पुमान् अनात्मानं मोहाद् अहमिति शरीरं कलयति। ततः कामक्रोधः प्रभृतिभिरमुं बन्धनगुणैः परं विक्षेपाख्या रजसौरुशक्तिर्व्यतयति। एताभ्यामेव शक्तिभ्यां बन्धः पुंसः समागतः याभ्यां विमोहितो देहं मत्वात्मानं भ्रमत्ययम्। बीजं संसृतिभूमिजस्य तु तमः देहात्मधीरङ्कुरः रागः पल्लवमम्बुकर्म तु वपुः स्कन्धोऽसवशाखिकाः। अग्राणीन्द्रियसंहतिश्च विषयाः पुष्पाणि दुःखं फलं नानाकर्मसमुद्भवं बहुविधं भोक्तात्र जीवः खगः। श्रुतिप्रमाणैकमते स्वधर्मनिष्ठातैवात्मविशुद्धिरस्य विशुद्धबुद्धेः परमात्मवेदनं। तेनैव संसारसमूलनाशः। मुञ्जादिशीकामिव दृश्यवर्गात् प्रत्यञ्चमात्मानमसङ्गमक्रियम् विविच्य तत्र प्रविलाप्य सर्वं तदात्मना तिष्ठति यः स मुक्तः। देहोऽयमन्नभवनोऽन्नमयस्तु कोशः चान्नेन जीवति विनश्यति तद्विहीनः। त्वक्चर्ममांसरुधिरास्थिपुरीषराशिः नायं स्वयं भवितुमर्हति नित्यशुद्धः। पूर्वं जनेरपि मृतेरतनायमस्ति जातक्षणक्षणगुणो नियतस्वभावः। नैको जडश्च घटवत् परिदृश्यमानः स्वात्मा कथं भवति भावविकारवेत्ता। कर्मेन्द्रियैः पञ्चभिरञ्चितोऽयं प्राणो भवेत् प्राणमयस्तु कोशः। येनात्मवानन्नमयोऽनुपूर्णः प्रवर्ततेऽसौ सकलक्रियासु। नैवात्मायं प्राणमयो वायुविकारः गन्ता गन्ता वायुवदन्तर्बहिरेषः। यस्मात् किञ्चित् क्वापि न वेत्तीष्टमनिष्टं स्वं वान्यं वा किञ्चन नित्यं परतन्त्रः। ज्ञानेन्द्रियाणि च मनश्च मनोमयः स्यात् कोशो ममाहमिति वस्तुविकल्पहेतुः। संज्ञादिभेदकलनाकलितो बलीयान् तत्पूर्वकोशमभिपूर्य विजृम्भते यः। मनोमयो नापि भवेत् परात्मा ह्याद्यन्तवत्वात् परिणामि भावात् दुःखात्मकत्वाद्विषयत्वहेतोः द्रष्टा हि दृश्यात्मतया न दृष्टः। बुद्धिर्बुद्धीन्द्रियैः सार्धं सवृत्तिकर्तृलक्षणः विज्ञानमयकोशः स्यात् पुंसः संसारकारणम्। अनुव्रजच्चित् प्रतिबिम्बिशक्तिः विज्ञानसंज्ञः प्रकृतेर्विकारः ज्ञानक्रियावानहमित्यजस्रं देहेन्द्रियादिष्वभिमन्यते भृशम्। अनादिकालोऽयमहं स्वभावः जीवः समस्तव्यवहारवोढा करोति कर्माण्यपि पूर्ववासनः पुण्यान्यपुण्यानि च तत्फलानि। भुङ्क्ते विचित्रास्वपि योनिषु व्रजन् आयाति निर्यात्यध ऊर्ध्वमेषः। अस्यैव विज्ञानमयस्य जाग्रत्स्वप्नाद्यवस्था सुखदुःखभोगः। अतो नायं परात्मा स्यात् विज्ञानमयशब्दभाक् विकारित्वाज्जडत्वाच्च परिच्छिन्नत्वहेतुतः दृश्यत्वाद्व्यभिचारित्वात् नानित्यो नित्य इष्यते। आनन्दप्रतिबिम्बचुम्बिततनुः वृत्तिस्तमो जृम्भिता स्यादानन्दमयः प्रियादिगुणकः। स्वेष्टार्थलाभोदयः पुण्यस्यानुभवे विभाति कृतिनाम् आनन्दरूपस्वयं भूत्वानन्दति यत्र साधु तनुभृन्मात्रः प्रयत्नं विना। आनन्दमयकोशस्य सुषुप्तौ स्फूर्तिरुत्कटा स्वप्नजागरयोरीषद् इष्टसन्दर्शनादिना। नैवायमानन्दमयः परात्मा सोपाधिकत्वात् प्रकृतेर्विकारात् कार्यत्वहेतो सुकृतक्रियायाः विकारसङ्घातसमाहितत्वात्। पञ्चानामपि कोशाणां निषेधे युक्तितश्रुतेः तन्निषेधावधिः साक्षी बोधरूपोऽवशिष्यते। योऽयमात्मा स्वयं ज्योतिः पञ्चकोशविलक्षणः अवस्थात्रयसाक्षी सन् निर्विकारो निरञ्जनः सदानन्दः स विज्ञेयः स्वात्मत्वेन विपश्चिता मिथ्यात्वेन निषिद्धेषु कोशेष्वेतेषु पञ्चसु सर्वाभावं विना किञ्चित् न पश्याम्यत्र हे गुरो। विज्ञेयं किमु वस्त्वस्ति स्वात्मनात्मविपश्चिता सत्यमुक्तं त्वया विद्वन् निपुणोऽसि विचारणे अहमादिविकारास्ते तदभावोऽयमप्यनु सर्वे येनानुभूयन्ते यस्वयं नानुभूयते तमात्मानं वेदितारं विद्धि बुद्ध्या सुसूक्ष्मया। जाग्रत्स्वप्नसुषुप्तिषु स्फुटतरं योऽसौ समुज्जृम्भते प्रत्यग्रूपतया सदाहमहमिति अन्तःस्फुरन्नेकधा नानाकारविकारभागिन इमान् पश्यन्नहं धीमुखान् नित्यानन्दचिदात्मना स्फुरति तं विद्धि स्वमेतं हृदि। ब्रह्माभिन्नत्वविज्ञानं भवमोक्षस्य कारणं येनाद्वितीयमानन्दं ब्रह्म सम्पद्यते बुधैः। सत्यं ज्ञानमनन्तं ब्रह्म विशुद्धं परं स्वतः सिद्धं नित्यानन्दैकरसं प्रत्यग् अभिन्नं निरन्तरं जयति। सद्ब्रह्मकार्यं सकलं सदैव सन्मात्रमेतन्न ततोऽन्यदस्ति अस्तीति यो वक्ति न तस्य मोहः विनिर्गतो निद्रितवत् प्रजल्पः। ब्रह्मैवेदं विश्वमित्येव वाणी श्रौती ब्रूतेऽथर्वनिष्ठा वरिष्ठा तस्मादेतद्ब्रह्ममात्रं हि विश्वं नाधिष्ठानाद्भिन्नतारोऽपि तस्य। सत्यं यदि स्याज्जगदेतदात्मनः अनन्तत्वहानिर्निगमाप्रमाणता असत्यवादित्वमपीशितु स्यात् नैतत्त्रयं साधुहितं महात्मनाम्। ईश्वरो वस्तु तद्वज्ञः न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि। इत्येवमेव व्यचीक्लृपत्। यदि सत्यं भवेद्विश्वं सुषुप्तावुपलभ्यतां यन्नोपलभ्यते किञ्चित् अतो सत्स्वप्नवन्मृषा। अतः पृथङ् जगत्परात्मनः पृथक् प्रतीतिस्तु मृषा गुणाहिवत् आरोपितस्यास्ति किमर्थवत्ता अधिष्ठानमाभाति तथा भ्रमेण तत्त्वं पदाभ्यामभिधीयमानयोः ब्रह्मात्मनो शोधितयोर्यदित्थं श्रुत्या तयोस्तत्त्वमसीति सम्यक् एकत्वमेव प्रतिपाद्यते मुहुः। ऐक्यं तयोर्लक्षितयोर्न वाच्ययोः निगद्यतेऽन्योन्यविरुद्धधर्मिणोः खद्योतभान्वोरिव राजभृत्ययोः कूपाम्बुराश्योः परमाणुमेर्वोः तयोर्विरोधोऽयमुपाधिकल्पितः न वास्तवः कश्चिदुपाधिरेषः। ईशस्य माया महदादिकारणं जीवस्य कार्यं शृणु पञ्चकोशाः। एतावुपाधी परजीवयोस्तयोः सम्यङ् निरासेन परो न जीवः। राज्यं नरेन्द्रस्य भटस्य खेटकः तयोरपोहेन भटो न राजा। ततस्तु तौ लक्षणया सुलक्ष्यौ तयोरखण्डैकरसत्त्वसिद्धये नालं जहत्या न तथा जहत्या किन्तु भयार्तात्मिक एव भाव्यम्। सदेव दत्तोऽयमितीह चैकता विरुद्धधर्मांशमपास्य कथ्यते। यथा तथा तत्त्वमसीति वाक्ये विरुद्धधर्मानुभयत्र हित्वा संलक्ष्य चिन्मात्रतया सदात्मनोः अखण्डभावः परिचीयते बुधैः। एवं महावाक्यशतेन कथ्यते ब्रह्मात्मनौरैक्यमखण्डभावः। मृत्कार्यं सकलं घटादि सततं मृण्मात्रमेवाभितः तद्वत्सज्जनितं सदात्मकमिदं सन्मात्रमेवाखिलं। यस्मान्नास्ति सतः परं किमपि तत् सत्यं स आत्मा स्वयं तस्मात् तत्त्वमसि प्रशान्तममलं ब्रह्माद्वयं यत्परम्। निद्राकल्पितदेशकालविषयज्ञात्रादि सर्वं यथा मिथ्या तद्वदिहापि जाग्रति जगत् स्वाज्ञानकार्यत्वतः। यस्मादेवमिदं शरीरकरणः प्राणाहमाद्यप्यसत् तस्मात् तत्त्वमसि प्रशान्तममलं ब्रह्माद्वयं यत्परम्। ब्रह्मात्मनो शोधितयोः एकभावावगाहिनी निर्विकल्पा च चिन्मात्रा वृत्तिः प्रज्ञेति कथ्यते। सुस्थिता सा भवेद्यस्य जीवन्मुक्तः स उच्यते। यस्य स्थिता भवेत् प्रज्ञा यस्यानन्दो निरन्तरः प्रपञ्चो विस्मृतप्रायः स जीवन्मुक्त इष्यते। वर्तमानेऽपि देहेऽस्मिन् छायावदनुवर्तिनी। अहंता ममता भावः जीवन्मुक्तस्य लक्षणम्। अतीताननुसन्धानं भविष्यदविचारणम् औदासीन्यमपि प्राप्ते जीवन्मुक्तस्य लक्षणम्। गुणदोषविशिष्टेऽस्मिन् स्वभावेन विलक्षणे सर्वत्र समदर्शित्वं जीवन्मुक्तस्य लक्षणम्। इष्टानिष्टार्थसम्प्राप्तौ समदर्शितयात्मनि उभयत्राविकारित्वं जीवन्मुक्तस्य लक्षणम्। साधुभिः पूज्यमानेऽस्मिन् पीड्यमानेऽपि दुर्जनैः समभावो भवेद्यस्य स जीवन्मुक्त इष्यते। विज्ञातब्रह्मतत्त्वस्य यथा पूर्वं न संसृतिः अस्ति चेन्न स विज्ञात ब्रह्मभावो बहिर्मुखः। अहं ब्रह्मेति विज्ञानात् कल्पकोटिशतार्जितं सञ्चितं विलयं याति प्रबोधात् स्वप्नकर्मवत्। यत्कृतं स्वप्नवेलायां पुण्यं वा पापमुल्बणं सुप्तोत्थितस्य किं तत् स्यात् स्वर्गाय नरकाय वा। स्वमसङ्गमुदासीनं परिज्ञाय नभो यथा न श्लिष्यते यति किञ्चित् कदाचिद्भाविकर्मभिः। न नभो घटयोगेन सुरागन्धेन लिप्यते तथात्मोपाधियोगेन तद्धर्मैर्नैव लिप्यते। ज्ञानोदयात् पुरारब्धं कर्म ज्ञानान्न नश्यति अदत्त्वा स्वफलं लक्ष्यम् उद्दिश्योत्सृष्टबाणवत्। व्याघ्रबुद्ध्या विनिर्मुक्तः बाणः पश्चात्तु गोमतौ न तिष्ठति चिनत्येव लक्ष्यं वेगेन निर्भरम्। उपादितादात्म्यविहीन केवल ब्रह्मात्मनैवात्मनि तिष्ठतो मुनेः प्रारब्धसद्भावकथानयुक्ता स्वप्नार्थसम्बन्धकथेव जाग्रतः। अजो नित्य इति ब्रूते श्रुतिरेषा त्वमोघवाक् तदात्मना तिष्ठतोऽस्य कुतः प्रारब्धकल्पना। शरीरस्यापि प्रारब्धकल्पना भ्रान्तिरेव हि अध्यस्तस्य कुतः सत्त्वम् असत्त्वस्य कुतो जनिः अजातस्य कुतो नाशः प्रारब्धमसतः कुतः। ज्ञानेनाज्ञानकार्यस्य समूलस्य लयो यदि तिष्ठत्ययं कथं देह इति शङ्कावतो जडान् समाधातुं बाह्यदृष्ट्या प्रारब्धं वदति श्रुतिः। वेदान्तसिद्धान्तनिरुक्तिरेषा ब्रह्मैव जीवः सकलं जगच्च अखण्डरूपस्थितिरेव मोक्षः ब्रह्माद्वितीये श्रुतयः प्रमाणम्। धन्योऽहं कृतकृत्योऽहं विमुक्तोऽहं भवग्रहात्। नित्यानन्दस्वरूपोऽहं पूर्णोऽहं त्वदनुग्रहात्। स्वाराज्यसाम्राज्यविभूतिरेषा भवत्कृपा श्रीमहितप्रसादात्। प्राप्ता मया श्रीगुरवे महात्मने नमो नमस्तेस्तु पुनर्नमोऽस्तु। स्वमेव सर्वतः पश्यन् मन्यमानस्वमद्वयं स्वानन्दमनुभुञ्जानः कालं नय महामते। इति श्रुत्वा गुरोर्वाक्यं प्रश्रयेण कृतानतिः स तेन समनुज्ञातः ययौ निर्मुक्तबन्धनः। गुरुरेवं सदानन्दसिन्धौ निर्मग्नमानसः पावयन् वसुधां सर्वां विचचार निरन्तरम्। इत्याचार्यस्य शिष्यस्य संवादेनात्मलक्षणं निरूपितं मुमुक्षूणां सुखबोधोपपत्तये। संसाराध्वनितापभानुकिरणप्रोद्भूतदाहव्यता खिन्नानां जलकाङ्क्षया मरुभुवि भ्रान्त्या परिभ्राम्यताम्। अत्यासन्नसुधाम्बुधिं सुखकरं ब्रह्माद्वयं दर्शयन्ति एषा शङ्करभारती विजयते निर्वाणसन्दायिनी।